सुखम् बन्धप्रमुच्यते साङ्ख्ययोगौ पृथग् बाला प्रवदन्ति न पण्डिताः एकमप्यास्थितः सङ्गे उभयोविन्दते फलम् यत् साङ्ख्यैः प्राप्यते स्थानम् तद्योगैरपि गम्यते एकम् साङ्ख्यम् च योगम् च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः मा योगयुक्तो मुनि ब्रह्मा नचिरेनादि गच्छति योगयुक्तो विसुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा, भूतात्मा। गुरुन्नापि नलिप्तये नैवकिञ्चित् करोमि इति न्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिग्रन् अस्मि गच्छन् स्वपन् स्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन्निमिषन्नपि इन्द्रियान्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्यादाय कर्माणि सङ्गञ्चत्वा करोति यहा लिप्यते न स पद्मपत्रमिवाम्बसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गम् त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्टि किम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन् न न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगम् स्वभावस्तु प्रवर्तते नादत्ते कस्यचित्पापं न चैव सुकृतं विभुः अज्ञानेनावृतज्ञानम् न्ति जन्तवः ॐ तत्सदिति श्रीमद्भगवद्गीता सुपनिषत्तु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः